व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य द्वितीयपादस्य विचारः चलति। तत्र पूर्वदिने यानि सूत्राणि व्याख्यातानि अभवन् तेषु अन्तिमं सूत्रम् आसीत् श्रोत्रियश्छन्दोधीते इति सूत्रविषये विचारः काशिकादृष्ट्या भाष्यदृष्ट्या सञ्जात आसीत्, किञ्चित् अद्यापि तस्मिन् विषये विचारः क्रियते अस्माभिः। अत्र भाष्यकारः पूर्वं प्रश्नं स्थापितवान्, अत्र किं निपातनं भवति, किं निपात्यते इति। तस्य विषये वार्तिककारः वार्तिकं प्रास्तौत यत् श्रोत्रियश्छन्दोधीत इति वाक्यार्थे पदवचनम्, अर्थात् छन्दोधीते इति विग्रहे इति वाक्यस्य अर्थे श्रोत्रियन् इति एतत् पदं तत्र निपात्यते। तेन श्रोत्रिय शब्दस्य छन्दोध्ययनकर्ता छन्द इति अर्थः तस्य भवति। एवं रूपेण एतस्य निपातन विषये अत्र प्रतिपादनं भगवता भाष्यकारेण अथ च वार्तिककारेण कृतमासीत्। कैयटः अत्र किञ्चित् एतस्य व्याख्यानं कुर्वन् कथयति। वाक्यर्थस्य सम्बन्धरूपस्य क्रियारूपस्य च असत्त्वभूतत्वात् श्रोत्रिय शब्दस्य च सत्त्वभूतार्थाभिधायित्वात् वाक्यार्थग्रहणेन तदाश्रयः छन्दोध्यायी उपचारात् अभिहितः। तात्पर्यम् एवमस्ति, वाक्यार्थः कीदृशः सम्बन्धरूपः अथ च क्रियारूपः। तो सम्बन्धरूपस्य क्रियारूपस्य च वाक्यार्थस्य स्थितिः कथं भूता वर्तते, असत्त्वभूता रूपा वर्तते, अर्थात् द्रव्यवाचित्वं तत्र नास्ति। किन्तु यः श्रोत्रिय शब्दः वर्तते स च न च सम्बन्धं कथयति न च क्रियां कथयति, अपि तु सत्त्वभूतार्थं कथयति। तो श्रोत्रिय शब्दस्य सत्त्वभूतार्थाभिधायकत्वात् वाक्यार्थग्रहणेन तदाश्रयः छन्दोध्यायी यः अर्थः अत्र विचारितः भवति सः साक्षात् न भवति, अपि तु उपचारात् भवति, अर्थात् लक्षणया भवति इति वक्तुं शक्यते, आरोपात् भवति। कथं तर्हि अत्र समाधानम् अपेक्षितं वर्तते। तदा कैयटः कथयति, तत्र अविद्यमान प्रकृतिप्रत्यय विभागः श्रोत्रिय शब्दः निपात्यते। अत्र श्रोत्रिय शब्दः कीदृशः निपात्यते, यत्र न काचन प्रकृतिः वर्तते न च प्रत्ययः वर्तते,
अर्थात रूढ़ा श्रोत्रिय शब्द छंदोधीते इत्यस्मिन् अर्थे तत्रैव निपात्यते इत्यर्थः। तत्र प्रश्नः भवति श्रोत्रियन इति निपातनं भवता अभिहितं, तर्हि नकारः किमर्थः वर्तते तत्र, किं प्रयोजनं तत्रस्थस्य नकारस्य? तदा उच्यते नकारः स्वरार्थः, अर्थात नित्यादिर नित्यमिति सूत्रेण श्रोत्रिय शब्दः आद्युदात्तः भवति। तेन आद्युदात्तत्वं नित्करण सामर्थ्यात् व्यपवर्गाभावेपि। व्यपवर्गाभावः इत्यस्य तात्पर्यं वर्तते यतो हि यित् नित् यदा प्रत्ययः भवति तदा आद्युदात्तता आयाति, अत्र नित् इति प्रत्ययः नास्ति। अतः सूत्रियन इत्यत्र एतावान् भागः प्रत्ययः एतावान् भागः प्रकृतिः एवं रूपेण विभवर्गः नास्ति इति विभवर्गभागः इत्यस्य तात्पर्यं वर्तते। यतो हि नित् प्रत्यय परे आद्युदात्तता उच्यते इति रीत्या अत्र कथितं वर्तते। वस्तुतस्तु अत्र व्यवर्गाभावः नास्ति। कथमिति चेत् यतो हि इदन्तः निदन्तः यः समुदायः सः आद्युदात्तः भवति इति इत्यादि सूत्रस्य अर्थः वर्तते। अतः अत्र व्यपवर्गस्य आवश्यकता एव नास्ति। फलतः अत्र न कश्चन दोषः इति नागेशः कैयट कथने स्वीयं कथनम् उक्तवान्। अत्र किंचित् विचिकित्सा भवति। एतत् शास्त्रं व्याकरणशास्त्रम्, व्याकृतिकरणम् एतस्य स्वभावः। अतः संपूर्णस्य वाक्यस्य स्थाने प्रकृति प्रत्यय विभाग रहितस्य कस्यचित् शब्दस्य निपातनं चेत् क्रियते तर्हि व्याकरणोद्देश्य भंगः इति रीत्या अत्र भाष्यकारः वार्तिककारश्च अथवेत्यादिना अपरं पक्षं प्रस्तुतः। छंदो वा श्रोत्रभावः तदधीत इति घंश्च, अर्थात श्रोत्रियश्छंदोधीते इति सूत्रात् छंदोधीते इत्यर्थे छंदसः स्थाने श्रोत्र इति आदेशः भवति। घन प्रत्ययश्च तदधीते तद्वेद इति सूत्रेण भवति इति भाष्यकारः छंदसो वा श्रोत्र भाव तदधीत इति घंश्च इत्यस्य तात्पर्यं स्वशब्देन वक्ति भाष्यकारः। छंदसो वा श्रोत्र भावः निपात्यते तदधीते इत्यस्मिन् अर्थे घंश्च प्रत्ययः, अर्थात छंदस शब्दस्य श्रोत्र इति आदेशः, तदधीते तद्वेद इत्यर्थे तस्मादेव श्रोत्र शब्दात् घन प्रत्ययः भवति। एतत् सर्वं निपातनात् भवति श्रोत्रेश्छन्दोधीते इति सूत्रेण। अतः अयमेव विचारः तर्कसंगतः वर्तते। यतो हि एतस्मिन् निपातने प्रकृतेः अपि निपातनं भवति, प्रत्ययस्यैव निपातनं भवति। तेन प्रकृति प्रत्ययाभ्यां शब्दः व्युत्पाद्यः इति यः संकल्पः इति यश्च नियमः व्याकरणशास्त्रस्य तत्र काचन बाधा न भवति। अत्र कैयटः अपि विचारयति। अस्मिन् पक्षे घना अणः बाध प्रसंगात् छन्दः शब्दात् न सिद्ध्यति, छान्दस् शब्दः न सिद्ध्यति। अस्मिन् पक्षे घन प्रत्ययेन अण प्रत्ययस्य बाधात्
छन्दः अधीते छान्दसः इति रूपेण अत्र अण् प्रत्ययः न स्यात्। घन प्रत्ययेन तस्य बाधात्। इति तावत् इत्थं ग्रहणम् इत्यतः वा ग्रहणम् अनुवर्त्यम्। तावत् इत्थं ग्रहणम् इति लुग्वा इत्यस्मात् सूत्रात् वा इत्यस्य अनुवृत्तिः अत्र विधेया। तेन छान्दसः इत्यपि प्रयोगः भवति, श्रोत्रियः इत्यपि प्रयोगः भवति इति प्रथमः पक्षः। अपरः पक्षः अथवेत्यादिना कैयटः कथयति विशेषतः छन्दोऽध्यायिनि तदर्थानुष्ठायिनि श्रोत्रशब्दस्य निपातनात् अध्येत्रिमात्रे छान्दः शब्दस्य बाधः नास्ति। अर्थात् यदा छन्दोऽध्यायिनि तदर्थानुष्ठायिनि विषये अत्र श्रोत्रीय शब्दस्य निपातनं भवति, अतः अध्येत्रिमात्रे छन्दोधीते यः अनुष्ठानं न जानाति किन्तु छन्दसः अध्ययनं करोति तस्मिन् विषये छान्दसः इति तत्र प्रयोगः भवितुमर्हति, तत्र न काचन बाधा इति कैयटः तस्य विषये स्वकीयं मतं प्रास्तौ। अत्र एतस्मिन् विषये नागेशः कथयति छन्दोऽध्यायित्व तदर्थानुष्ठायित्व रूप विशेषवत्यर्थे श्रोत्रियः इति निपातनं वर्तते। तद भिन्नेऽर्थे छान्दस इति प्रयोग विषये न काचन बाधा। तो एवं रूपेण एतस्य सूत्रस्य कैयट दृष्ट्या नागेश दृष्ट्या कीदृशः विचारः इति अद्य अस्माभिः दर्शितः। अग्रे तावत् सूत्रं वर्तते श्राद्धमनेन भुक्तमिनिठनौ। एतत् सूत्रं कथयति श्राद्धम् इति प्रकृतिः, अनेन भुक्तम् इति अर्थः प्रत्ययार्थः वर्तते। तो अत्र काशिकाकारः कथयति श्राद्धम् इति प्रकृतिः, अनेन इति प्रत्ययार्थः, भुक्तम् इति प्रकृति विशेषणम्। तर्हि अत्र विग्रह स्वरूपं किं स्यात्? श्राद्धं भुक्तम् अनेन, श्राद्धम् अनेन भुक्तम् इति विग्रहः न भवितुमर्हति, अपि तु श्राद्धं भुक्तम् अनेन इति विग्रहः। अतएव अनेन इति प्रत्यार्थः भवति, भुक्तम् इति श्राद्धम् इति प्रकृतेः विशेषणं भवति। श्राद्ध शब्दात् भुक्तोपाधिकात् अनेन इत्यस्मिन् अर्थे इनि प्रत्ययः ठन् इति प्रत्ययः एतौ उभौ अपि प्रत्ययौ भवतः। अत्र प्रयोगः सिद्धति। तो श्राद्धं भुक्तम् अनेन इति श्राद्धि श्राद्धिकः, यदा इनि प्रत्ययः तदा श्राद्धि इति भवति, यदा ठन् प्रत्ययः तदा श्राद्धिकः इति भवति। अत्र एकः विचारः आवश्यकः वर्तते। कश्च सः विचारः? अत्र काशिकाकारः वदति इनिठनोः समानकालग्रहणम्, अर्थात यस्मिन् दिने भोजनं श्राद्ध भोजनं भवति व्यक्ति विशेषस्य निमन्त्रितस्य तस्मिन् दिने एव सः प्रयोगः भवति। श्राद्धि श्राद्धिकः इति प्रयोगः श्राद्ध भोजन कर्तरि तस्मिन् दिने भवति। अद्य अयं श्राद्ध भोजनं कृतवान्, तर्हि अद्यैव सः श्राद्धि इति श्राद्धिकः इति शब्दयोः व्यवहार विषयः भवितुमर्हति, श्वः न भवितुमर्हिष्यति। अतएव अत्र उच्यते इनिठनोः समानकालग्रहणम् अद्य भुक्ते श्राद्धे
श्वः श्राद्धिकः इति प्रयोगः न भवति इत्यर्थः। तो एवं अग्रे तावत् एतस् विषये वयं भाष्यग्रन्थं पश्यामः। भाष्यकारः कीदृशं स्वीयं विचारम् अत्र प्रस्तौति। अत्र भाष्यकारः कथयति इनिठनोः समानकालग्रहणम्। इनिठनोः विषये समानकालग्रहणं करणीयम्। अद्य भुक्ते श्वः श्राद्धिक इति मा भूत्। अत्र यतोहि श्राद्धम् अनेन भुक्तम्, तर्हि यस्मिन् दिने सः श्राद्धं भुङ्क्ते तस्मिन् दिने श्राद्धि भवतु, अपरदिने न भवतु इति कश्चन नियमः कुत्रापि न कथितः। अतः एवं भूतः नियमः निश्चेतव्यः यत् यः अद्य श्राद्धं भुक्तवान् तस्य कृतेव श्राद्धि इति श्राद्धिकः इति प्रयोगः भवेत् इति आशंका उपस्थापिता, जिज्ञासा उपस्थापिता भगवता भाष्यकारेण। वस्तुतः इयं जिज्ञासा भाष्यकारस्य नास्ति, कस्यचित् एकदेशिनः वर्तते। भाष्यकारस्तु एतस्य समाधानं करिष्यति। अतः अत्र समानकालग्रहणं करणीयं। यस्मिन् दिने भोजनं तस्मिन् दिने एव श्राद्धि श्राद्धिक इति व्यवहारः। तस्मिन् दिने एव श्राद्ध शब्दात् श्राद्धं भुक्तम् अनेन इति विग्रहे श्राद्ध शब्दात् इनि प्रत्ययः भवति, ठन् प्रत्ययः भवति, तेन श्राद्धिकः श्राद्धि इति प्रयोगः भवति। अत्र कैयटः प्रतिपादयति एतस्मिन् विषये। भुजिना समाने काले प्रत्यययोगो यथा स्यात्। समाने काले इत्युक्ते यस्मिन् काले भोजनं तस्मिन् काले एव तादृशः प्रयोगः। यस्मिन् काले भुजक्रिया आहि तृप्ति लक्षण विशेषानुवृत्तिः, अर्थात यस्मिन् दिने सा श्राद्धान्नं भुक्त्वा तृप्तः भवति तस्मिन् दिने एव सः श्राद्धि इति श्राद्धिकः इति संज्ञया व्यवहरणीयः। यस्मिन् काले भुजिक्रिया आहित तृप्ति लक्षण विशेषानुवृत्ति तस्मिन् एव श्राद्ध श्राद्धिक शब्दयोः उच्चारणं न तु कालांतरे इति विचारं तत्र प्रस्तुतवान् कैयटः। स च समानः कालः लोक प्रसिद्ध्यनुसारेण अद्यतन एव द्रष्टव्यः। अद्यतनः अद्यभवम् अद्यतनम्, तो अद्यतनः एव कालः तत्र द्रष्टव्यः। तेन द्वितीये दिवसे कस्यचित् अन्न परिणमितं तदा प्रत्ययाभावः। कदाचित् एवं भवति, कश्चित् श्राद्ध भोजनार्थी अतीव सुरुचितया अधिकं भुक्तवान्, तस्य भुक्तं श्राद्धम् अन्नं तस्मिन् दिने एव न परिणमितम्। द्वितीये दिने तस्य परिणमनं संजातम्। तदा द्वितीये दिने तस्य कृते श्राद्धि इति प्रयोगः न भवति इति तात्पर्यस्य विषयः। अत्र प्रश्नः भवति, यतो हि श्राद्धम् अनेन भुक्तम् इति ठनौ इति सूत्रे समान काल इति पदं नास्ति। तो यदा समान काल इति पदं नास्ति तर्हि कथम् एवं भूतः प्रयोगः स्यात् यस्मिन् दिने यः श्राद्धं भुक्तवान् तस्मिन् दिने एव तस्य कृते श्राद्धि श्राद्धिका इति प्रयोगः भवति, अपरदिने विषये न भवति इति चेत् सूत्रे
तथा निर्देशः भवेत् तदा इत्थं भवितुमर्हति। अनेन ज्ञायते इनिठनो समानकालग्रहणमिति वार्तिकम् अत्र निर्देशरूपेण स्वीकरणीयं वा इति काचन विप्रतिपत्तिः आयाति। तत्र विषये भाष्यकारः कथयति उक्तं वा, अत्र उक्तमस्ति। किम् उक्तमस्ति? यतो उक्तं वा इत्युक्तं भागवता भाष्यकारेण, किन्तु किमुक्तम् इत्यस्य कश्चन विचारः न प्रस्तुतः भाष्यकारेण, एवं उक्तः वर्तते। तदा उच्यते अनभिधानात् इत्युक्तं वर्तते। अर्थात् यत्र आचार्येण कश्चन भिन्नः निर्देशः न कृतः तदा तस्मिन् विषये अधिका कल्पना न कर्तुं शक्यते। यतो हि आचार्यः जानाति एतस्य एवं भूतः प्रयोगः व्यवहारे न भवति लोके इति कृत्वा तद्विषये कश्चन निर्देशोऽपि न दत्तः वर्तते। अतः यस्मिन् दिने यः श्राद्धं भुक्ते तस्य कृते तस्मिन् दिने एव श्राद्धिकः इति प्रयोगस्य व्यवहार्यता वर्तते, अपर दिने न भवति अनविधानात् इति कृत्वा तादृशः निर्देशः भगवता सूत्रकारेण न कृतः वर्तते। तो एवं विचारः अत्र भगवता भाष्यकारेण सम्यक्तया अत्र विचारः विहितः, व्याख्यानं विहितं सूत्रस्य। अग्रे तावत् सूत्रं वर्तते साक्षात् द्रष्टरि संज्ञायाम्। साक्षात् द्रष्टरि संज्ञायाम् इति सूत्र विषये विचारयति तावत् काशिकाकारः। साक्षात् शब्दः अव्ययम्। साक्षात् इति शब्दः अव्ययं वर्तते। एतस्य पाठः चादिगणे वर्तते। अतएव एतस्य साक्षात् प्रभृतिः च इति सूत्रेण तस्य गतिसंज्ञा अपि भवति। तो साक्षात् शब्दः अव्ययम्, तस्मात् इनिः प्रत्ययः भवति दृष्टरि वाच्ये। अर्थात अव्यय संज्ञकात् साक्षात् इति प्रातिपदिकात् दृष्टरि वाच्ये इनिः प्रत्ययः भवति। अत्र संज्ञा ग्रहणं किमर्थं? साक्षात् दृष्टरि इत्येव प्रयोगः सूत्रं स्यात्। संज्ञामिति किमर्थं वर्तते? यः साक्षात् पश्यति तस्य कृते साक्षी इति भवतु नाम। संज्ञा इति कथम् उच्यते? संज्ञाग्रहणम् अभिधेय नियमार्थम्। संज्ञाग्रहणम् इत्येव कृतं यत् कश्चन एवं भूतः जनः मार्गे गच्छन् वर्तते, सोऽपि सामान्येन पश्यति सर्वमपि। मध्ये काचन घटना घटिता भवति, तां घटनामपि तत्र विचारमकुर्वन्नेव पश्यति, किन्तु किं भवति तस्य विषये न जानाति। यतो हि तत्र मनः सन्निधानस्य अभावात्। अस्माद्धेतोः तस्य कृते साक्षी इति पदं न भवतु व्यवहार विषयः। एतदर्थम् अत्र संज्ञाग्रहणं कृतं। संज्ञाग्रहणम् अभिधेय नियमार्थम्, अभिधेयस्य नियमार्थं वर्तते। यः साक्षात् द्रष्टा वर्तते तस्य कृते एव साक्षी शब्दस्य प्रयोगः स्यात्, अन्यस्य कृते न भवेत् इत्यर्थम् अत्र संज्ञाग्रहणं वर्तते। ते साक्षात् द्रष्टा इति साक्षी। साक्षात् द्रष्टा इत्यस्य तात्पर्यं केवलं साक्षात् पश्यति घटना विशेषं यः स साक्षी भवति।
तो एवं अत्र तत्र प्रयोग एतस्य विग्रह कीदृशः स्यात् कश्च अत्र तत्र कः अर्थः अत्र स्यात् प्रत्यार्थः कः भवेत् तदा उच्यते अत्र प्रत्ययार्थः द्रष्टा इति साक्षात् इति प्रकृतिः इनि इति प्रत्ययः साक्षात् द्रष्टा इति साक्षी अत्र साक्षी साक्षिणौ साक्षिणः इति एतस्य प्रयोगः भवति साक्षिणो साक्षिणः संज्ञाग्रहणात् उपद्रष्टा एव उच्यते न तु दाता साक्षित्वेन गृह्यते न च गृहीता यथा कश्चन उत्तमर्णः तत्र कस्मैचित् अधमर्णाय द्रव्यं ददाति तदा तस्य द्रव्यदानस्य ऋणस्य कश्चन अन्यः साक्षात् स्थित्वा सम्यक्तया ऋणदान कर्म पश्यति स एव साक्षी भवितुमर्हति यद्यपि ऋणदान समये अधमरणोऽपि विद्यते उत्तमरणोऽपि विद्यते कश्चन अतिरिक्तः अपि जनः वर्तते किन्तु यः अतिरिक्तः उत्तमाधमरण भिन्नः स एव दृष्टृत्वेन साक्षित्वेन गृह्यते उत्तमर्णः अपि न गृहीतः भवति साक्षीपदेन अधमरणोऽपि न गृहीतः भवति अतएव अत्र कथ्यते संज्ञाग्रहणात् उपद्रष्टा एव उच्यते न दाता न गृहीता वा एवं रूपेण अत्र एतस्य व्याख्यानम् अत्र विहितं काशिकाकारेण भाष्यकारः अत्र किं विचारयति पश्यामस्तावत् भाष्यकारः संज्ञायाम् इति किमर्थम् इत्येव जिज्ञासाम् अत्र उपस्थापयति पूर्वम् तस्य समाधान विषये कथयति त्रिभिः साक्षात् द्रष्टव्यं भवति स एव प्रसंगः ऋण विषयकः यत्र त्रयः जनाः भवन्ति के च त्रयः जनाः त्रिभिः साक्षात् द्रष्टव्यं भवति ऋणं यश्च ऋणं ददाति सोऽपि साक्षात् द्रष्टा भवति यस्मै च ऋणम् अधमरणाय दीयते सोऽपि साक्षात् द्रष्टा भवति यश्च उपद्रष्टा न च ददाति न च गृह्णाति केवलं ऋणदान कर्म पश्यति तत्र सर्वत्र प्रत्ययः प्राप्नोति अर्थात् साक्षी शब्दस्य व्यवहार विषयकः विषयः अधमरणोऽपि स्यात् उत्तमरणोऽपि स्यात् उपद्रष्टा अपि भवेत् किन्तु अत्र यः उपद्रष्टा वर्तते तस्मिन्नेव साक्षी इति व्यवहारः स्यात् उत्तमाधमरणयोः न स्यात् इति कृत्वा अत्र संज्ञाग्रहणं क्रियते इति भाष्यकारस्य तात्पर्यम् तो संज्ञाग्रहण सामर्थ्यात् धनिकान्ते वासिनोर्न भवति अत्र धनिकान्ते वासिनोः ग्रहणम् अत्र कृतम् भगवता भाष्यकारेण उत्तमाधमरणयोः ग्रहणं न कृतम् किमर्थम् इत्यपि चिन्तनीयं वर्तते यतोहि भाष्यकारः न कदाचित् अन्यथा वक्ति तस्य किमपि तत्र विशेषतात्पर्यं भवति अत्र एतद् विषये
धनिक इति शब्देन तु न काचन हानिः, यतो हि धनिक इति पदेन उत्तमवर्णस्य ग्रहणं भवितुमर्हति, यतो हि यः धनिकः स एव ऋणं दातुम् अर्हति, स एव उत्तमवर्णः भवितुमर्हति। यश्च धनहीनः स कथं कस्मैचित् ऋणं दद्यात्। अतः धनिक इति पदे न काचिन विचिकित्सा वर्तते काचित्, किन्तु अत्र अंतवासी शब्दे विचिकित्सा वर्तते। अंतवासी शब्दस्य अन्ते गुरुसन्निकटे वसति विद्याध्ययनाय इति अंतेवासी। यः गुरुसन्निकटे विद्याध्ययनाय वसति स एव अंतेवासी भवति। अंतेवासी नाम शिष्यः, शास्त्राध्ययनकर्ता। अत्र शिष्यत्वम् अधमरणे कथम् अस्ति? अत्र कैयटः कथयति पारतन्त्र्य रूप धर्मात् शिष्यसाधर्म्यं भवति अधमरणे। शिष्यसाधर्म्यात् पारतन्त्र्यात् अधमरणः उच्यते। अंतेवासी शब्दे यथा शिष्यस्य गुरुपारतन्त्र्यं वर्तते, गुरु निरूपित पारतंत्रम शिष्य, तथैव उत्तमर्ण निरूपित पारतंत्रम अधमरणे। अत्र पारतंत्र रूपम साधर्म्यमादाय अधमरणे अंतेवासी शब्दस्य प्रयोगः कृतः वर्तते इति तात्पर्यमस्ति। फलतः अत्र संज्ञाग्रहण सामर्थ्यात् उपद्रष्टा या वर्तते स एव साक्षिपद व्यवहार विषयः भवति। यश्च उत्तमवर्णः यश्च अधमवर्णः तयोः ग्रहणम् अत्र साक्षी इति पदेन न भवति, संज्ञा इति ग्रहणात् इति एतेव रूपेण अत्र भाष्यकारः व्याख्यातवान्। तथैव कैयटः अपि भाष्यग्रन्थस्थैव अत्र व्याख्यानं कृतवान्। अत्र कैयटः संज्ञायति इति संज्ञा इति अर्थः एवं व्यपदिश्यमानः अभिधीयते इति संज्ञा विषये व्याख्यानं कृतवान् कैयटः। तद्विषये नागेशः कथयति संज्ञायते इत्यर्थक संज्ञा शब्देन साक्षात् द्रष्टृत्वेन व्यवह्रियमाणः अर्थः अभिधीयते। संज्ञा शब्देन साक्षात् दृष्टृत्वेन व्यवह्रियमाणः अर्थः साक्षी रूपः अत्र विधीयते इति तात्पर्यम्। एवं व्यवह्रियमाणे अर्थे एव इनि प्रत्ययः भवति। अस्तु तावत् अत्र विचारः सञ्जातः। अग्रे तावत् सूत्रं वर्तते क्षेत्रियच् परक्षेत्रे चिकित्स्या। क्षेत्रियच् परक्षेत्रे चिकित्स्या एतस्य सूत्रस्य कीदृशं व्याख्यानं कश्चार्थः एतद्विषये काशिकाकारः वक्ति। अत्र क्षेत्रियच् इति निपातनम् कस्मिन् अर्थे? परक्षेत्रे चिकित्स्यः इत्येतस्मिन् वाक्यार्थे। परक्षेत्रे चिकित्स्यः इत्येतस्मिन् वाक्यार्थे क्षेत्रियच् इति निपातनं भवति। परक्षेत्रादवा तत्र इति सप्तमी समर्थात् चिकित्स्या इत्येतस्मिन् अर्थे घच प्रत्ययः पर शब्दलोपश्च निपात्यते।
अत्र क्षेत्रीयच इति निपातनस्य मुख्यं तात्पर्यं किं वर्तते इति विषये काशिकाकारः विवृणोति। सः कथयति अत्र परक्षेत्र शब्दः परक्षेत्रे चिकित्स्यः इति विग्रहः। तत्र चिकित्स्यः इति प्रत्ययार्थः, परक्षेत्रम् इति प्रकृतिः। तो अत्र परक्षेत्र इति प्रकृतेः परक्षेत्रे इति विग्रहे चिकित्सा इत्येतस्मिन् अर्थे अत्र कार्यद्वयं भवति निपातनात्। किञ्च कार्यद्वयम्? पूर्वपदस्य लोपः घच प्रत्ययश्च। अत्र परक्षेत्र इति शब्दे पूर्वपदं किमस्ति? पर इति। अत्र पर इत्यस्य लोपः भवति, घच इति प्रत्ययः भवति। घच इति प्रत्यये संजाते अत्र घ इत्यस्य स्थाने ये इति आदेशे अत्र क्षेत्रीय इति रूपं भवति। परक्षेत्रे चिकित्स्यः क्षेत्रीयः व्याधिः, क्षेत्रीयं कुष्ठम् इत्येवम् उदाहरणानि सन्ति। अत्र परक्षेत्रं कथं सिद्ध्यति? यतोहि क्षेत्रं शरीरं, तो स्वकीयम् एव शरीरं चिकित्स्यं भवति। अस्माकं शरीरे या काचन व्याधिः तस्य चिकित्सा भवति। परक्षेत्र इत्यनेन कस्य ग्रहणं? स्वक्षेत्रमेव गृहीतं भवति चिकित्सार्थं। तदा उच्यते परक्षेत्रं जन्मान्तर शरीरं। जन्मान्तर शरीरं वर्तते, तत्र चिकित्स्यः क्षेत्रीयः इति स्वरूपं वर्तते। असाध्यः अप्रत्याख्येयः व्याधिः उच्यते। व्याधिः कः? यस्य निराकरणं न भवितुमर्हति, असाध्यः व्याधिः। तो असाध्यः यः व्याधिः सः तत्र व्याधि असाध्यः यः तत्र व्याधिः सः एव अत्र तत्र क्षेत्री इति शब्देन उच्यते। असाध्यः अप्रत्याख्येयः व्याधिः उच्यते क्षेत्रीयः इत्यनेन। नामृतस्य निवर्तते। तो अमृत नामृतस्य निवर्तते। अर्थात यावत् मृत्युर्न भवति तावत् तस्य निवृत्तिर्न भवितुमर्हति। न अमृतस्य निवर्तते। यः अमृतः वर्तते, मृतः नास्ति, सः व्याधि तस्य न निवर्तते। अथवा क्षेत्रीयं विषं यत् परक्षेत्रे परशरीरे संक्रम्य चिकित्स्यते। एवं भूतं किंचित् विषं वर्तते, यः परक्षेत्रे परशरीरे वर्तते, तस्य सान्निध्यात् अस्मासु अपि संक्रमितं भवति। तत्परक्षेत्रे परशरीरे यत् संक्रम्य अस्माकं शरीरे आगतं तद्विषमपि क्षेत्रीयं कर्तते, तच्चिकित्स्यं भवति। अथवा परक्षेत्रीयाणि तृणानि यानि सस्यार्थे क्षेत्रे जातानि, परक्षेत्रे जातानि तृणानि तानि चिकित्स्यानि नाशयितव्यानि इत्यर्थः। अथवा तत्र क्षेत्रीयः पारदारिकः, परदाराः परक्षेत्रं, तत्र चिकित्सा निगृहीतव्यः इति क्षेत्रीयः पारदारिकः एवं रूपेण अनेके प्रयोगाः, अनेके तत्र व्यवहारविषयाः अत्र काशिकाकारेण दर्शिताः सन्ति। अत्र भाष्यदृष्ट्या एतस्य सूत्रस्य विचारः अस्माभिः विधातव्यः वर्तते।
भाष्यकारः अत्र किं चिन्तयति? भाष्यकारः तावत् तमेव प्रश्नम् अत्रापि करोति, किं निपात्यते? श्रोत्रियः श्रोत्रियवत्, क्षेत्रियः श्रोत्रियवत्। यथा श्रोत्रिय इति शब्दः निपातना सिद्ध्यति तथैव क्षेत्रिय इति शब्दोऽपि निपातना सिद्ध्यति। क्षेत्रियः श्रोत्रियवत् निपात्यते परक्षेत्रे चिकित्सा इत्येतस्य वाक्यस्य अर्थे क्षेत्रियच इत्येतत् पदं निपात्यते इत्यर्थः। एवं अत्र क्षेत्रीय इत्यतः पूर्वम् अस्माभिः उक्तम् आसीत् परक्षेत्र इति शब्दात् अत्र घच् प्रत्ययः, परशब्दस्य लोपः, क्षेत्र शब्दात् घच् प्रत्यय कृते सति क्षेत्री इति शब्दः निपात्यते। तस्यैव स्वरूपमादाय क्षेत्रियच्। अतः क्षेत्र इति शब्दः इयच् इति अर्थात् घच् इत्यत्र घ स्थाने इ इति आदेशे कृते इयच् इति निर्देशः क्षेत्रियत् इति पदं निपात्यते इत्युक्तं वर्तते। अत्र परक्षेत्रे इति प्रतीकमादाय कैयटः कथयति जन्मांतर शरीरे चिकित्सा व्याधि असाध्यत्वात् क्षेत्रीयः परक्षेत्रे धान्यार्थे क्षेत्रे यानि तृणानि जातानि विनाश्यानि तानि क्षेत्रियाणि तथा परदारे निग्राह्य क्षेत्रियः तथा परशरीर संक्रम्य यदिदं यद्विषं चिकित्सते तत्क्षेत्रियम्। अर्थात् क्षेत्रीय शब्दस्य तत्र असाध्य व्याधि विषये, परक्षेत्रीय तृणादि विषये, परदार विषये, पर शरीरे संक्रमित विष विषये क्षेत्रीय शब्दस्य व्यवहारः भवति। अग्रे तावत् भाष्य ग्रंथः वर्तते परक्षेत्रादवा तत्र चिकित्स्य इति परलोपो घच्च। अर्थात परक्षेत्र शब्दात् चिकित्से इत्यर्थे अत्र परक्षेत्र शब्दे यः पर घटकः अंशः तत्र तस्य लोपः भवति, घच् इति प्रत्ययश्च भवति। परक्षेत्रादवा तत्र चिकित्से इत्यस्मिन् अर्थे परलोपः निपात्यते, घच् इति प्रत्ययः भवति, परक्षेत्रे चिकित्सा क्षेत्रियः। एवं रूपेण भाष्यकारः तस्य व्याख्यानं कृतवान्। अनेन किम् आयाति? वस्तुतः क्षेत्रीय शब्दस्य असाध्य व्याधि विषये, परकीय क्षेत्र धान्यार्थे यत् क्षेत्रं वर्तते तत् तृण विषये, परदा निग्राह्य परदार विषये, पर शरीर संक्रमित विष विषये इति क्षेत्रीय शब्दस्य प्रयोगः भवति। किन्तु अत्र उदाहरण रूपेण भगवता भाष्यकारेण चिकित्सार्थे अत्र क्षेत्रीय शब्दः गृहीतः। अनेन ज्ञायते अत्र क्षेत्रीयः इति शब्दः अत्र वस्तुतः साक्षात् अत्र भवति, अन्यत्र उपचारात् भवति इति वक्तुं शक्यते। अन्यथा चिकित्स्यादि इति विषये अत्र कथनीयं स्यात्। किन्तु कोशादिषु एते सर्वेष्वर्थेषु क्षेत्रीय शब्दस्य प्रयोगः भवति इति कृत्वा कैयटेन तादृशं व्याख्यानं विहितम्। एवं एतेषां त्रयाणामपि सूत्राणां व्याख्यानं सञ्जातम्। अद्य विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।